నా పేరు నిహాల్, నా అమ్మ పేరు మానస, నా నాన్న పేరు మహేంద్ర, నా భగవద్గీత టీచర్ సుధావాణి గారు. ఇంకా నేను మొత్తం ఫస్ట్ చాప్టర్ చెప్పబోతున్నా. ఓం శ్రీ కృష్ణాయ పరమాత్మనే నమః. శ్రీమద్ భగవద్గీత అత ప్రథమోऽధ్యాయः. అర్జున విషాద యోగः. ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమావేతాయుత్సవः మామకాః పాండవశ్చైవ కిమకుర్వత సంజయ. సంజయ ఉవాచ దృష్ట్వా తు పాండవాनीकां व्यूढां दुर्योधनस्तदा आचार्यामुपसंगम्य राजा वचनमब्रवीत् पश्येतां पाण्डुपुत्राणाम् आचार्या महतीं च मुं व्यूढां द्रुपदपुत्रेण तव शिष्येन धीमता अत्र शूरमहेश्वासाः भीमार्जुनसमायुधि युयुधानुविराटश्च द्रुपदश्च महारथः हृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित्कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथः अस्माकं तु विशिष्टाय तन्निबोधद्विजोत्तमा नायका मम सैन्यस्य सज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामाविकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्वदमे तेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः कर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे అయనేసు చ చదువుకుంటున్నావా సర్వేషు నిహాల్? యథాభా చూడకుండా చెప్పు. చూసి చూడకుండానే చదువుతున్నావా? చెప్తున్నా. ఉమ్. అయనేసు చ సర్వేషు యథాభాగమवस्थिताः భీష్మమేవాభిరక్షन्तు భవంతः సర్వ ఏవ హి తస్యా సంజనయన్ హర్షం కురు వృద్ధః పితామహः సింహనాదం వినద్యోచైః शङ्खं दद्मौ प्रतापवान् तथा शङ्काश्च भैर्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्येत् स शब्दस्तु मलोऽभवत् ततः स्वेधैर्य एरित्य महति स्यन्दने स्थितः माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः पाञ्चजन्यं हृषीकेशः देवदत्तं धनञ्जयः पान्द्रं दद्ममहाशङ्खं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सह देवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथाः धृष्टद्युम्नो विराटश्च सात्विकिश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्व एव महारथाः सौभद्रश्च महाबाहुः शङ्खान् दद्मुः प्रतापवान् सघोषोधार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमलोऽव्यनुनन्दयन् अत व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः हृषीकेशं तदा वाक्य इदमाहमहीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेक्षित यावदेतान्निरीक्ष्येऽहं योद्धुकामनवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं या एते समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः संजय उवाच एवमुक्तो हृषीकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां समहीक्षिताम् उवाच पार्थ पश्येत समवेतान् कुरुनिति तत्रापश्य स्थितान् पार्थः पितॄनथ पितामहान् आचार्यान् मातॄन् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा शशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धुनवस्थितान् कृपया परयाविष्टः निषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युत्सं समुपस्थितां सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संसते हस्तः त्वच्चैव परिदह्यते न शक्नोमि पश्यामि भ्रमतीव च मे मनः
निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो न च श्रेयो न पश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च ता इमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च यावदेतानि येषामर्थे काङ्क्षतमः न च राज्यं भोगा सुखानि च ता इमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः तत्त्वैता तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तदा एतान् न हन्तुमिच्छामि ज्ञातोऽपि मधुसूदन अपि त्रैलोक्यराजस्य हेतो किं नु महि कृते निहत्य दार्तराष्ट्राणः का प्रीतिः स्यात् जनार्दन पापमेवाश्रयेदस्म हत्वैतान् ततायिनः तस्मान्नर्हा वयं हन्तुं दार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्यामि माधव यद्यपि तेन पश्यन्ति लोभोपहतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः पापादस्मानि वर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्न अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रजिष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टास्तु वार्ष्णेय जायते वर्णसङ्करः सङ्करो नरका एव कुलज्ञानां कुलस्य च पतन्ति पितरो ह्येषं लुप्तपिण्डोदकक्रियाः दोषैरेतैकुलज्ञानं वर्णसङ्करकारकैः उत्स्यजन्ते जातिधर्माः कुलधर्मा सनातनाः कुलधर्मा शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन परके नियतं वासः भवतीति नुशुश्रुमा अहो बत महत्पापं कर्तुं व्यवस्थिता वयं यद्राज्य यद्राज्य सुखलोभेन हन्तुं यद्राज्य सुखलोभेन हन्तुं स्वजनमुद्यताः यदि माम प्रतिकारम् अशस्त्रशस्त्रपाणयः दार्तराष्ट्ररणे हन्युः तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वा अर्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः మధ్యలో మధ్యలో కొన్ని కొన్ని చోట్ల పోయి నువ్వు శాంతం చెప్పేటప్పుడు మొత్తం మొత్తం చెప్పాలి పరిశుష్యతి అట్లా ఒక లాస్ట్ ఆ లెటర్ వచ్చేదాకా చెప్పాలి సుఖానిచ్చ ఆ చా వచ్చేటప్పటికి ఎగిరిపోతుంది సుఖానిచ్చ అది ఒకటి మహాహ అది వదిలేటప్పుడు లాస్ట్ది కూడా కరెక్ట్ గా ఫోర్త్ శ్లోకాలు అత్ర శూరా అది శూరా దీర్ఘం రాలేదు ఆరో శ్లోకంలో రథః అన్నావు రథాహ రథాహ రెండు చోట్ల కూడా అట్లాగే అయింది దీర్ఘాలు నీకు మొదటి నుంచి అదే ప్రాబ్లం మిస్ అవుతూ ఉంటాం మధ్యలో మధ్యలో కొంచెం మహాప్రాణాలు ఒకటి రెండు చోట్ల మిస్ అయినాయి కరెక్ట్ చేసుకో మహాప్రాణాలు గట్టిగా ఉండాలి ముక్కలుగా చెప్పకూడదు ఒకటే సెంటెన్స్ లా చెప్పేయాలి కరెక్ట్ గా సరే అదర్వైజ్ అంతా బానే ఉంది ఓకేనా కీప్ ఇట్ అప్